ॐ जातवेदसे सुनवामसो मम राति गतो निदहति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धुन्धुरितात्यग्निः तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारजानं यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवतो काजतनजाय चय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्दनावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकम् बोध्यभिता तनूना पृतनाजितकम् सहमानमुग्रमग्निगुम् हुवेम परमात्सधस्थात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्रोषि कमीड्यो अध्वरेषु सनाच्च होतानम् यश्च सत्सि स्वाञ्चाग्रे तनुवम् विप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवील्लोक इह मादयन्ताम् कात्याजनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः।